अन्धन्तमः प्रविशन्ति ये सम्भूतिमुपासते ततो भूय इव ते तमोज सम्भूत्याग्मुरताः अन्यदेवाहुः सम्भवादन्यदाहुरसम्भवात इति शुश्रुमधीराणां जेनस्तद्विचक्षिरे सम्भूतिं च विनाशं च स्तद्वेदो भयगुंसः विनाशेन मृत्युं तीर्त्वा सम्भूत्यामृतमश्नुते अन्धन्तमः प्रविशन्ति ये विद्यामुपासते ततो भूय इव ते तमोज सम्भूत्याग्मुरताः अन्यदेवाहुर्विद्याय अन्यदाहुरविद्यायाः इति शुश्रुमधीराणां जेनस्तद्विचक्षिरे विद्यां च तस्तद्वेदो भजगुंसः अविद्यायां मृत्युं तीर्त्वा विद्ययामृतमश्नुते तायुरनिलममृतमथेदं दशमान्तग्ं शरीरं ॐ मा क्रतो स्मर क्लिबे स्मर कृतग्स्मर अग्ने नय सुपथाराजे अस्मान् विषवान् जाति तन्नै जाति तद्दूरे तद्वन्तिके तदन्तर्स्य सर्पस्य तादु सर्पस्यास्य वाज्यतः यस्तु सर्पाणि भूतान्यात्मन् देवानि पश्यति सर्वभूते खोचात्मानं ततो न विचिकित्सति यस्मिन् सर्वाणि भूतान्यतः तत्र को नो हाहाकः शोक एकत्वमनुष्यतः स प्रजगाच्छुक्रमकायमप्रणविष्णाविरग्नो शुद्धमपापविद्धं नाकाविर्मङ्घे परिभूः स्वयं भोज्जादात्यतोर्थं व्यददाच्छश्वतीभ्यः समभ्यः अन्धन्तमः प्रविशन्ति ये सम्भूतिमुपासते ततो भूय इव ते तमोज सम्भूत्याग्मुरताः अन्यदेवाहुः सम्भवादन्यदाहुरसम्भवात इति शुश्रुमधीराणां जेनस्तद्विचक्षिरे सम्भूतिं च विनाशं च स्तद्वेदो भयगुंसः विनाशेन मृत्युं तीर्त्वा सम्भूत्यामृतमश्नुते अन्धन्तमः प्रजीविखेच्छतगुंसमाः एवैतैनन्नधेतोऽस्ति न कर्मत्यतेन रे असुज्जानामते लोकाः अन्धेन तमसावृताः तांस्ते प्रेत्याभिगच्छन्ति जे के